तस्मै पद्मनाभाख्यजोगिने। ससीतामूलरामार्चा गोजे गजपदे स्थिता। सीता नमस्तस्मै श्रीमन्द्रहरिभिक्षवे। साधिता किल सत्तत्त्वं बाधिता किल दुर्मदम्। बोधिता किल सन्मार्गं माधवाख्यजतिं भजे। यो विद्यारण्यविपिनं तत्त्वमस्य जिनाच्छिनद्। तच्छोभ्यतीर्थाय नमस्तस्मै महात्मने। स वा कामधेनुर्नः कामितार्थान् प्रयच्छति। देवेतं जजोगीन्द्रं कामबाणच्छिदं सदा। आद्यतत्त्वैतन्धकारप्रद्योतनमहर्निशम्। विद्याधिराजं सुगुरुं हृद्यामितगुरुं भजे। इन्द्रारूढपदादक्तं राजेन्द्रमुनिसेवितं। श्रीकवीन्द्रमुनिं वन्दे भजतां चन्द्रसन्निभम्। वासुदेवपदद्वन्द्ववारिदारक्तमानसम्। पदव्याख्यानुकुशलं वागीशयतिमाश्रजे। मण्डपजनाब्दीन्दो रामो व्यासपदार्चकः। गुरुर्भूजात् कामितार्थप्रदायकः। आकेरलं ददा सेतुमागङ्गं जा हिमालयम्। निराकृताद्वैतशैवं विबुधेन्द्रगुरुं भजे। सप्तरात्रं कृष्णवेण्यां ऋषिद्वा पुनरुत्विजम्। तामित्रगुरुं वन्दे विबुधेन्द्रकरोद्भवम्। पदैरपहृता मूलरामार्चा गुरुमनुग्रहा। नीता नमस्तस्मै रघुनन्दनभिक्षवे। चकारोपवादेन त्रिवारं भूप्रदक्षिणम्। तस्मै नमो जतीन्द्राय श्रीसुरेन्द्रपदस्विने। भक्तानां मान विभास्वन्तं सुमतीन्द्रगुरुं भजे। कृपारसामृतां बोधिमपारमहिमान्वितम्। उपास्महे तपो मूर्तिमुपेन्द्रगुरुपुङ्गवम्। मन्दारजनसन्दोहमन्दारतरुसन्निभम्। मन्दारगुरुप्रख्यं वन्दे वादीन्द्रदेशिकम्। सुधातलविख्यातं वैराग्यादिगुणार्णवम्। वेदवेदाङ्गचतुरं वसुतेन्द्रगुरुं भजे। देवदेशीलाय वरदाय वरार्थिनां। जनसिंहाय वरदेन्द्राय ते नमः। करुणीमण्डले ख्यातं धैर्यादिगुणबृंहितम्। कृताशेषपादीपं धीरसिंहगुरुं भजे। भूदेवन्दपादाब्जं भूतिमन्दमभीष्टदम्। भूतले साधु विख्यातं भुवनेन्द्रगुरुं भजे। देवादमद्भूतदुगतं वित्समाश्रयम्। जनाभीष्टदातारं सुबोधेन्द्रगुरुं भजे। विद्यारदहितं सुजनामोदकारिणम्। गुरोत्तमगुरुप्रख्यं सुजनेन्द्रगुरुं भजे। सुदासारार्थतत्त्वज्ञं दुरत्रपदमं सदा। गुरुप्रख्यं सुज्ञानेन्द्रगुरुं भजे। सुदां भूतं सुज्ञानेन्द्रसुदाम्बुदो। सेप्यं सुधर्मेन्द्रगुरुं भजे। धर्मेन्द्रकराब्जोत्तं सुविद्वन्मणिराजितम्। मृष्टान्नप्रदातारं सुगुणेन्द्रगुरुं भजे। ज्ञादया सर्वसुबुधानन्ददायकान्। मुनिं वन्दे सदा विद्यागुरून् मम। कवलोल्लादमार्ताण्डं सुगुणाकरम्। शास्त्रासक्तहृदयं सुकृतीन्द्रगुरुं भजे। सुदाद्यमलसद्बोधं सुकीर्तिविलसद्धिजम्। संस्तुत्य सुगुणं सुशीलेन्द्रगुरुं भजे। सुशीलेन्द्रकराब्जोत्तं सुशान्त्यादिगुणार्णवम्। प्रवचनासक्तं सुभरतीन्द्रगुरुं भजे। सुखतीर्थपदाब्दीन्दुं सुधीन्द्रसुतदेवकम्। परिमलासक्तं सुजमीन्द्रगुरुं भजे। सुयमीन्द्रकराब्जोत्तं सुविद्याबोधकं तदा। रामपूजाढ्यं सुजजीन्द्रगुरुं भजे। सुधीजनसुमन्दारं सुधीन्द्रसुतसुप्रियं। सुषमीन्द्रगुरुं वन्दे सुजतीन्द्रकरोद्भवम्। सुषमीन्द्रकराब्जोत्तं राघवेन्द्रगुरुप्रियं। सुजतीन्द्रगुरुं वन्दे मूलरामार्चने रथम्। श्रीसुरेन्द्रगुरोर्पादपद्मे रागस्य वीडना। नकतलोपेते सेवे शिष्यालि सेविते। अस्मद्गुरुचरणानां चरणाभरणा गुरः प्रणिमं चरणं गलये। सकलश्रेयो निलयो निरन्तरन्नाः। येभ्यो माता मधुमत्पिन्वादे पयःपीयूषन्द्यौरदितिरत्रि परः। शुष्मान् वृषभरान् स्वप्ना सत्ताङ्गादित्या अनुमदा स्वस्तजे। देवापित्रे विश्वदेवाय वृष्णेर्यज्ञेर्विधेम नमदा हविर्भिः। बृहस्पते सुप्रजा वीरवन्तो भजग्स्यामपतजोरदीना। संयोरावृणीमहे यज्ञाय दातुं यज्ञपतये। स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं। न अस्तु द्विपदे। शञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः। सहस्राक्षः सहस्रपात्। भूमिं विश्वतो भृत्वा। अत्यतिष्ठद्धजाङ्गुलम्। पुरुषदेवेदगुं सर्वं। यद्भूतं यच्च भव्यम्। उतामृतत्वस्येशानः। तन्नेनातिरोहति। एतावानस्य महिमा। ततोऽध्यायागश्च पूरुषः। त्रिपादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुनः यत्पुरुषेण हविषा देवा यज्ञमतन्वदा वसन्तो अस्यासीदाद्यम् युष्म युष्मः शरद्धविः सप्तास्यासन् परिधजः सप्त समिधः कृताः देवाजद्यज्ञन्तन्वानाः अभद्नन् पुरुषं पशुं संयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः समृतं मृजदाज्यम् पशुगुस्तागश्चक्रे वाजव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् ऋजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः पापोह जग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः अतिथाव्यकल्पयन् मुखं किमस्य गौ बाहू बाहुरोपादावुच्छेदे ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः तदस्य यद्वैश्यः अभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत आभ्या आसीदन्तरिक्षम् तीक्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम्मकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् व्रजयश्च दस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमजजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्ते यत्र पूर्वे दाद्याः सन्ति देवाः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदतः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनजन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वदे श्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनं व्याक्तम् इष्टं मनीषाणा अमुं मनिजाना सर्वं मनीषाणा संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुजेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः। ॐ केशवाय नमः, ॐ नारायणाय नमः, ॐ माधवाय नमः, ॐ गोविन्दाय नमः, ॐ विष्णवे नमः, ॐ मधुसूदनाय नमः, ॐ त्रिविक्रमाय नमः, ॐ वामनाय नमः, ॐ श्रीधराय नमः, ॐ ऋषिकेशाय नमः, ॐ पद्मनाभाय नमः, ॐ दामोदराय नमः, ॐ सङ्कर्षणाय नमः, ॐ वासुदेवाय नमः, ॐ प्रद्युम्नाय नमः, ॐ अनिरुद्धाय नमः, ॐ पुरुषोत्तमाय नमः, ॐ दोक्षजाय नमः, ॐ नारसिंहाय नमः, ॐ अच्युताय नमः, ॐ जनार्दनाय नमः, ॐ उपेन्द्राय नमः, ॐ हरये नमः, ॐ श्रीकृष्णाय नमः, ॐ मत्स्याय नमः, ॐ कूर्माय नमः, ॐ वराहाय नमः, ॐ नारसिंहाय नमः, ॐ वामनाय नमः, ॐ भार्गवाय नमः, ॐ रामाय नमः, ॐ कृष्णाय नमः, ॐ बुद्धाय नमः, ॐ कल्किने नमः, ॐ विश्वाय नमः, ॐ विष्णवे नमः, ॐ वषट्काराय नमः, ॐ भूतभव्यवोद्भवे नमः, ॐ भूतकृते नमः, ॐ भूतवृते नमः, ॐ भावाय नमः, ॐ भूतात्मने नमः, ॐ भूतभावनाय नमः। ॐ भूतात्मने नमः। ॐ परमात्मने नमः। ॐ मुक्तानां परमागतये नमः। ॐ अव्यया नमः। ॐ पुरुषा नमः। ॐ साक्षिणे नमः। ॐ क्षेत्रज्ञाय नमः। ॐ अक्षराय नमः। ॐ योगाय नमः। ॐ योगविदां नेत्रे नमः। ॐ प्रधानपुरुषेश्वराय नमः। ॐ नारसिंह उपशे नमः। ॐ श्रीमते नमः। ॐ केशवाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ रस्मै नमः। ॐ सर्वाय नमः। ॐ शर्वाय नमः। ॐ शिवाय नमः। ॐ स्थाणवे नमः। ॐ भूतादये नमः। ॐ अव्यायधये नमः। ॐ सम्भवाय नमः। ॐ भावनाय नमः। ॐ भर्त्रे नमः। ॐ प्रभवाय नमः। ॐ प्रभवे नमः। ॐ ईश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ शम्भवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महास्वनाय नमः। ॐ अनादिनिधनाय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुरुत्तमाय नमः। ॐ अप्रमेयाय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्वष्ट्रे नमः। ॐ दविष्टाय नमः। ॐ दविराय ध्रुवाय नमः। ॐ अग्राख्याय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रदर्दनाय नमः। ॐ प्रभूताय नमः। ॐ त्रिगगुत्थाम्ने नमः। ॐ पवित्राय नमः। ॐ मङ्गलाय वरस्मै नमः। ॐ ईशानाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय नमः। ॐ श्रेष्ठाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ भूगर्भाय नमः। ॐ माधवाय नमः। ॐ मधुसूदनाय नमः। ॐ ईश्वराय नमः। ॐ विक्रमिणे नमः। ॐ नन्विने नमः। ॐ मेधाविने नमः। ॐ विक्रमाय नमः। ॐ क्रमाय नमः। ॐ अनुत्तमाय नमः। ॐ दुरादर्शाय नमः। ॐ कृतज्ञाय नमः। ॐ हृदये नमः। ॐ आत्मवदे नमः। ॐ दुरेजाय नमः। ॐ शरणाय नमः। ॐ शर्मणे नमः। ॐ ईश्वरेतसे नमः। ॐ प्रजाभवाय नमः। ॐ अन्ये नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ प्रत्ययाय नमः। ॐ सर्वदर्शनाय नमः। ॐ अजाय नमः। ॐ सर्वेश्वराय नमः। ॐ मृदाङ्गवाणये नमः। ॐ अक्षोभ्याय नमः। ॐ सर्वप्रहरणायुधाय नमः। ॐ सर्वप्रहरणायुधाय नमः। ॐ नम इति भद्रं ददातु। ॐ शान्ति शान्ति शान्तिः। वीणापणबलासिदम् कृतञ्जीवञ्च किञ्चित् अङ्गानि स्नेव विद्धि तत् अदृश्यकस्तृश्यध्यायत अस्माज्जाता मे मिथूचरन् पुत्रो निरृत्या वै देहः अचेतायश्च चेतनः सतं मणिमविन्दत् सोऽनङ्गुलिरावयत् ग्रीवः प्रत्यमुञ्चत् सोऽजिह्वो असश्चता नैतमृषिं विदित्वा नगरं प्रविशेत् यदि प्रविशेत् विधौ चरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्ने रथं तिष्ठा एकाश्वमेकयोजनम् एकचक्रमेकधुरम् वा तत्राजिगतं विभो।